तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य ಸಂಶಯಃ. ಆದುದರಿಂದ ಹೇ ಅರ್ಜುನ, ಸದಾ ನನ್ನನ್ನೇ ಸ್ಮರಿಸುತ್ತಾ ನಿನ್ನ ಕರ್ತವ್ಯವನ್ನು ಮಾಡು. ಮನಸ್ಸು ಬುದ್ಧಿ ನನಗೆ ಅರ್ಪಿತವಾಗುವುದಾದರೆ ನೀನು ನನ್ನನ್ನೇ ಪಡೆಯುವುದರಲ್ಲಿ ಸಂಶಯವಿಲ್ಲ. Therefore, remember me at all times and fight the war. With your mind and intellect fixed on me, you will undoubtedly attain me. तस्मात् सर्वेषु कालेषु तस्मात् सर्वेषु कालेषु तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मामनुस्मरयुध्य च मामनुस्मरयुध्य च. तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः मामे वैश्यस्य संशयः मामे वैश्यस्य संशयः मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः. तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः. तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः. तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य ಸಂಶಯಃ. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ.